पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् शान्ताकारं महात्मानं पद्मनाभं सनातनं करुणासागरं देवं वन्दे विष्णुं जगद्गुरुम् भक्तानां मानसं नित्यं यस्य नाम्ना प्रफुल्लितम् तन्नारायणमीशानं हृदि नित्यं भजाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् क्षीरोदार्णवमध्यस्थं लक्ष्मीकान्तं दयानिधिं शङ्खचक्रगदा पद्मधारिणं प्रणमाम्यहम् अनन्तशेषशयनं विश्वपालनतत्परं सर्वलोकैकनाथं तं भक्तिभावेन चिन्तये पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् यस्य स्मरणमात्रेण नश्यन्ति व्याधिसङ्कटा यस्य कीर्तनमात्रेण पूयते भुवनत्रयम् पापनाशकरं देवं मुक्तिदं मोक्षदायकं सर्वाभीष्टप्रदाकारं विष्णुमीशं नमाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् मत्स्यरूपधरं देवं कूर्मरूपं कृपानिधिं वराहं नृहरिं वन्दे धर्मसंस्थापनप्रियम् रामकृष्णादिरूपेण भक्तरक्षणतत्परम् अवतारैर्बहुर्भूमौ धर्ममार्गप्रवर्तकम्
प्रदर्शकं पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् एकादश्याव्रतेनैव यस्य प्रीतिर्विवर्धते उपवासजपध्यानैः भक्तानां हितकारकम् परमैकादशी पुण्या मोक्षद्वारप्रकाशिका तस्यान्त्वा पूजयाम्यद्य प्रसीद पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् अज्ञानतिमिरं घोरं ज्ञानदीपेन नाशय भक्तिमार्गे मनो नित्यं स्थिरं मे कुरु माधव कामक्रोधादिदोषेभ्यः रक्ष मां करुणानिधे त्वत्पादपद्मसेवायां जीवनं सफलं कुरु पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् गङ्गातीरे वनान्ते वा मन्दिरे वा गृहेऽपि वा यत्र हरिर्गीयते तत्र तिष्ठसि माधव भक्तहृत्पद्ममध्येऽन्तुं नित्यं दिव्येन तेजसा आनन्दामृतवर्षेण पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् शान्ताकारं महात्मानं पद्मनाभं सनातनं करुणासागरं देवं वन्दे विष्णुं जगद्गुरुम् भक्तानां मानसं नित्यं यस्य नाम्ना प्रफुल्लितम् तन्नारायणमीशानं हृदि नित्यं भजाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् क्षीरोदार्णवमध्यस्थं लक्ष्मीकान्तं दयानिधिं शङ्खचक्रगदा पद्मधारिणं प्रणमाम्यहम् अनन्त
शयनं विश्वपालनतत्परं सर्वलोकैकनाथं तं भक्तिभावेन चिन्तये पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् यस्य स्मरणमात्रेण नश्यन्ति व्याधिसङ्कटाः यस्य कीर्तनमात्रेण पूयते भुवनत्रयम् पापनाशकरं देवं मुक्तिदं मोक्षदायकं सर्वाभीष्टप्रदाकारं विष्णुमीशं नमाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् मत्स्यरूपधरं देवं कूर्मरूपं कृपानिधिं वराहं नृहरिं वन्दे धर्मसंस्थापनप्रियम् रामकृष्णादिरूपेण भक्तरक्षणतत्परम् अवतारैर्बहुर्भूमौ धर्ममार्गप्रदर्शकम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् एकादशाव्रतेनैव यस्य प्रीतिर्विवर्धते उपवासजपध्यानैः भक्तानां हितकारकम् परमैकादशी पुण्या मोक्षद्वारप्रकाशिका तस्यां त्वां पूजयाम्यद्य प्रसीद पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् अज्ञानतिमिरं घोरं ज्ञानदीपेन नाशय भक्तिमार्गे मनो नित्यं स्थिरं मे कुरु माधव कामक्रोधादिदोषेभ्यः रक्ष मां करुणानिधे त्वत्पादपद्मसेवायां जीवनं सफलं कुरु पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् गङ्गातीरे वनान्ते वा मन्दिरे वा गृहेऽपि वा यत्र हरिर्गीयते तत्र तिष्ठसि माधव भक्तहृत्पद्ममध्ये नित्यं दिव्येन तेजसा आनन्दामृत
वर्षेण पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् शान्ताकारं महात्मानं पद्मनाभं सनातनं करुणासागरं देवं वन्दे विष्णुं जगद्गुरुम् भक्तानां मानसं नित्यं यस्य नाम्ना प्रफुल्लितम् तन्नारायणमीशानं हृदि नित्यं भजाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् क्षीरोदार्णवमध्यस्थं लक्ष्मीकान्तं दयानिधिं शङ्खचक्रगदा पद्मधारिणं प्रणमाम्यहम् अनन्तशेषशयनं विश्वपालनतत्परं सर्वलोकैकनाथं तं भक्तिभावेन चिन्तये पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् यस्य स्मरणमात्रेण नश्यन्ति व्याधिसङ्कटा यस्य कीर्तनमात्रेण पूयते भुवनत्रयम् पापनाशकरं देवं मुक्तिदं मोक्षदायकं सर्वाभीष्टप्रदाकारं विष्णुमीशं नमाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् मत्स्यरूपधरं देवं कूर्मरूपं कृपानिधिं वराहं नृहरिं वन्दे धर्मसंस्थापनप्रियम् रामकृष्णादिरूपेण भक्तरक्षणतत्परम् अवतारैर्बहुर्भूमौ धर्ममार्गप्रदर्शकं पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम्
जपध्यानैः भक्तानां हितकारकम् परमैकादशी पुण्या मोक्षद्वारप्रकाशिका तस्यां त्वां पूजयाम्यद्य प्रसीद पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् अज्ञानतिमिरं घोरं ज्ञानदीपेन नाशय भक्तिमार्गे मनो नित्यं स्थिरं मे कुरु माधव कामक्रोधादिदोषेभ्यः रक्ष मां करुणानिधि त्वत्पादपद्मसेवायां जीवनं सफलं कुरु पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् गङ्गातीरे वनान्ते वा मन्दिरे वा गृहेऽपि वा यत्र हरिर्गीयते तत्र तिष्ठसि माधव भक्तहृत्पद्ममध्येऽन्तं नित्यं दिव्येन तेजसा आनन्दामृतवर्षेण पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् शान्ताकारं महात्मानं पद्मनाभं सनातनं करुणासागरं देवं वन्दे विष्णुं जगद्गुरुम् भक्तानां मानसं नित्यं यस्य नाम्ना प्रफुल्लितम् तन्नारायणमीशानं हृदि नित्यं भजाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् क्षीरोदार्णवमध्यस्थं लक्ष्मीकान्तं दयानिधिं शङ्खचक्रगदा पद्मधारिणं प्रणमाम्यहम् अनन्तशेषशयनं विश्वपालनतत्परं सर्वलोकैकनाथं तं भक्तिभावेन चिन्तये पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं
भुवनत्रयम् पापनाशकरं देवं मुक्तिदं मोक्षदायकं सर्वाभीष्टप्रदाकारं विष्णुमीशं नमाम्यहम् पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् मत्स्यरूपधरं देवं कूर्मरूपं कृपानिधिं वराहं नृहरिं वन्दे धर्मसंस्थापनप्रियम् रामकृष्णादिरूपेण भक्तरक्षणतत्परम् अवतारैर्बहुर्भूमौ धर्ममार्गप्रदर्शकं पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् एकादशाव्रतेनैव यस्य प्रीतिर्विवर्धते उपवासजपध्यानैः भक्तानां हितकारकम् परमैकादशी पुण्या मोक्षद्वारप्रकाशिका तस्यां त्वां पूजयाम्यद्य प्रसीद पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् अज्ञानतिमिरं घोरं ज्ञानदीपेन नाशय भक्तिमार्गे मनो नित्यं स्थिरं मे कुरु माधव कामक्रोधादिदोषेभ्यः रक्ष मां करुणानिधे त्वत्पादपद्मसेवायां जीवनं सफलं कुरु पुरुषोत्तमं देवं वन्देऽहं भक्तवत्सलम् नारायणं जगन्नाथं शरण्यं प्रणमाम्यहम् गङ्गातीरे वनान्ते वा मन्दिरे वा गृहेऽपि वा यत्र हरिर्गीयते तत्र तिष्ठसि माधव भक्तहृत्पद्ममध्ये नित्यं दिव्येन तेजसा आनन्दामृतवर्षेण